तन्त्रशान्तिस्तोत्रम्। नश्यन्तु प्रेतकुष्माण्डा नश्यन्तु दूषका नराः साधकानां शिवा सन्तु आम्नाय परिपातिनां जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्त्याः जयन्ति साधकाः सर्वे विशुद्धाः साधकाश्च ये जयन्ति पूजसन्याचार सम्पन्नाका नराः नन्दन्तु चाणिमा सिद्धाः नन्दन्तु कुलपालकाः देवताः सर्वे तर्पयन्तु इन्द्राद्या वासुदेवताः चन्द्रसूर्याद्यो देवास्तर्पयन्तु भक्ति तथा मम नक्षत्राणि ग्रहा योगा कर्णा राश्यश्च ये सर्वे ते सुखिनो यान्तु सर्पा नश्यन्तु पक्षिणः पश्वस्तुर्गा चैव पर्वताः कन्द्रा गुहाः ऋष्यो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु सर्वदा स्तुता मे विदिताः सन्तु सिद्धास्तिष्ठन्तु पूजकाः ये पापधियः सुदूषणरता मन्निन्दका पूजने वेदाचार विमर्दने श्रीहृदया भ्रष्टस्य ये साधकाः दृष्ट्वा चक्रं पूर्वमन्दहृदया ये कोलिका दुष्कासते ते यान्तु विनाशमत्र सम्य श्रीभैरवस्याज्ञा द्वेष्टारः साधकानां सदैवाम्नाय दूषिकाः डाकिनीनां मुखे यान्तु तृप्तास्तत्पिशितैः स्तुतः ये वा शक्तिप्रायणः शिवप्राये वैष्णवः साधवः सर्वस्मादखिले सुराधिपं यं सेव्यं सुरेशं ततां शक्तिं विष्णुधिया शिवं च सुधिया श्रीकृष्णबुद्धया च ये सेवन्ते त्रिपुरं त्वभेदमतयो गच्छन्तु मोक्षन्तु ते शत्रवो नाश्मायान्तु मम निन्दाक्रचये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ततः परं पठे स्तोत्रम् आनन्दस्तोत्रमुत्तमम् श्रीशान्तिस्तोत्रं सम्पूर्णम्।